याचेऽहं पुत्रसन्तानं भवन्तं पद्मलोचन देहि मे तनयं कृष्ण त्वामहं शरणं गतः। अस्माकं पुत्रसम्पत्ते चिन्तयामि जगत्पते शीघ्रं मे देहि दातव्यं भवता मुनिवन्दिता। वासुदेव जगन्नाथ श्रीपते पुरुषोत्तम कुरु मां पुत्रदत्तं च कृष्णदेवेन्द्रपूजिता। कुरु मां पुत्रदत्तं च यशोदाप्रियनन्दन मह्यं च पुत्रसन्तानं दातव्यं भवता हरे। वासुदेव जगन्नाथ गोविन्द देवकीसुता देहि मे तनयं राम कौसल्याप्रियनन्दन पद्मपत्राक्ष गोविन्द विष्णो वामन माधव देहि मे तनयं सीता देहि मे तनयं सीता प्राणनायक राघव कंजाक्ष कृष्ण देवेन्द्र मंडितमुनिवन्दिता लक्ष्मणाग्रज श्रीराम देहि मे तनयं सदा देहि मे तनयं राम दशरथप्रियनन्दन सीतानायक कंजाक्ष मुचुकुन्द वरप्रदा विभीषणस्येयालङ्का प्रदत्ता भवता पुरा अस्माकं तत्प्रकारेण तनयं देहि माधव भवदीयपदाम्भोजे चिन्तयामि निरन्तरं देहि मे तनयं सीता प्राणवल्लभ राघव रामा मत्काम वरदा पुत्रोत्पत्तिफलप्रदा देहि मे तनयं श्रीश कमलासन वंदिता राम राघव सीते स लक्ष्मणानुज देहि मे भाग्यवत्पुत्र संतानं दशरथात्मज श्रीपते देवकी गर्भ संजाता यशोदा प्रियनंदन देहि मे तनयं राम कृष्ण गोपाल माधव कृष्ण माधव गोविंद वामनाच्युत शंकर देहि मे तनयं श्रीश गोपबालक नायक गोपबाल महाधन्य गोविंदाच्युत माधव देहि मे तनयं कृष्ण वासुदेव जगत्पते दिशतु पुत्रं देवकी नन्दनोऽयं दिशतु शीघ्रं भाग्यवत्पुत्रलाभं दिशतु श्रीशो राघवो रामचन्द्रो दिशतु पुत्रं वंशविस्तारहेतोः धीयतां वासुदेवेन तनयो मत्प्रियसुतः कुमारो नन्दनः सीता नायकेन सदा मम राम राघव गोविन्द देवकीसुत माधव देहि मे तनयं श्रीसा गोपबालकनायक वंशविस्तारकं पुत्रं देहि मे मधुसूदन सुतं देहि त्वामहं शरणं गतः ममाभीष्टसुतं देहि कंसारे महदवाच्युता सुतं देहि त्वामहं शरणं गतः चन्द्रार्ककल्पपर्यन्तं तनयं देहि माधव सुतं देहि त्वामहं शरणं गतः विद्यावन्तं बुद्धिवन्तं श्रीमन्तं तनयं सदा देहि मे तनयं कृष्ण देवकीनन्दन प्रभो नमामि त्वां पद्मनेत्र सुतलाभाय कामदं मुकुन्दं पुण्डरीकाक्षं गोविन्दं मधुसूदनं भगवन् कृष्ण गोविन्द सर्वकाम फलप्रदा देहि मे तनयं स्वामिन् त्वामहं शरणं गतः स्वामिन् त्वं भगवन् राम कृष्णमाधव कामदा देहि मे तनयं नित्यं त्वामहं शरणं गतः तनयं देहि गोविन्द कञ्जाक्षकमलापते सुतं देहि त्वामहं शरणं गतः पद्मापते पद्मनेत्र प्रद्युम्नजनकप्रभो सुतं देहि त्वामहं शरणं गतः शङ्खचक्रगदा खड्ग सारङ्गपाणे रमापते देहि मे तनयं कृष्ण त्वामहं शरणं गतः नारायण रमानाथ राजीव पत्रलोचन सुतं मे देहि देवस्य
సుతం మే దేహి దేవేశ పద్మపద్మానువందిత రామమాధవ గోవింద దేవకీవరనందన రుక్మిణీనాథ సర్వేశ నారదాదిసురార్చిత దేవకీసుత గోవింద వాసుదేవ జగత్పతే దేహి మే తనయం శ్రీస గోపబాలక నాయక మునివందిత గోవింద రుక్మిణీవల్లభ ప్రభో దేహి మే తనయం కృష్ణ త్వామహం శరణం గతః.